यथा मन्वन्तराधिपः तव भुव महाभागः सावर्ण्यस्तनयोरवेः स्वारोचिशेन्दरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूव शत्रवो भूपाः कुला विध्वंसिनस्तदा तस्य दैरभवद्युद्धमति प्रबलदण्डिनः न्यूनैरपि सदैर्युद्धे कोला विध्वंसिभिर्त्रिधाः ततः स्वपुरमायातु निजदेशाधिपोऽभवत् आक्रान्तस्य महाभारतिस्तदा प्रबलादिभिः अमात्तेरपरिभिर्तुष्टे दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतम् तत्रा विश्वपुरे ततः ततो मृगया व्याजेन अतः स्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामदहनं वनम् सदरत्राशममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्चापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालञ्च मुनिना तेन सत्कृताः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोऽचिन्तयत्तदा दत्त मम त्वा दृष्टमानसः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरम् हि तत् मद्वृत्तैस्तैरदद्भृत्तैः धर्मतः पाल्यते न वा न जाने सप्रधानो मे शूरोऽहस्ति सदा मदः मम वैरिवशय्यातकान् भोगान्युपलप्स्यते एमवानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवम् चेत्य कुर्वन्त्यन्यमही भृताम् असत्क्रियशीलस्तैः कुर्वद्भिः सततम् व्ययम् सञ्जितः सोऽपि दुःखेन क्षयम् कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्शसः स्वपष्टस्तेन कस्त्वम् भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वम् दुर्मला इव लक्ष्यसे इत्याकण्डवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच ततम् वैश्य अश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्याहमुत्पन्नाधनिनाङ्गुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैत्तारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चात्तबन्धुभिः सोऽहम् न वेत्मि पुत्राणाम् कुशलान् कुशलात्मिकान् प्रवृत्तिम् भजमानाम् जाराणाम् जात्र संस्थितः किन्न तेषाम् गृहे क्षेममक्षेमम् किन्न साम्प्रतम् कथम् ते किन्न सत्कृत्ता पुरुवृत्ताः किन्न मे सुताः राजोवाचान् हि निरस्तो भवान् बुद्धैः पुत्रदारादिभिर्धनैः एष किम् भवतस्तेह मनोबद्धादिमानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मत्कदम् वदः किम् करोमि न बद्धादि मम निष्ठुरताम् मनः हि सङ्गत्यमित्रस्नेहम् न लुब्धैः निराकृतः पतिः स्वजनः तञ्जहाति।